राशविकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्ष भालचन्द्रो गजाननः द्वादशैतानि नामानि पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटस्यैव विघ्नं तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिसितासिद्धरतां पूजितो या सुरासुरैः शरविनर्तसमये गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सर्वदा सर्वकारेषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते गुरुमस्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्देवरस्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिर्धुवानीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां हे जना परुपासते तेषां नित्याभियुक्तानां योगं क्षेमं वहाम्यहम् अस्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तं यं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकारेषु त्र्यस्ते भुवनेश्वरा देवादिसन्तु नासिद्धिं ब्रह्मैशान जनार्दनः विश्वे सम्माधवं दण्डे दण्डपाणिं च भैरवं वन्दे काशीगुहां गङ्गां भवानीर्मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देवो सर्वकारेषु सर्वदा विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरा सरस्वतीं प्रणम्यादौ सर्वकामार्थसिद्धये शुभकामार्थसिद्धये धर्मकामार्थसिद्धये श्रीमन्महागणाधिपतये नमः।